पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरं संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरं संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरं हिन्दुधर्मं समाजं च पवित्रां संस्कृतिं तथा संरक्ष्य ननु कुर्याम विश्वं शान्तिसमन्वितम्। सर्वेभ्यः युगादिपर्वदिनस्य शुभाशयाः। मम नाम कविता। अहं फ्रिस्को संस्कृतिकेन्द्रस्य कार्यकर्त्री अस्मि। क्रोधि नाम नववत्सरस्य शुभाशयाः। एषः नववत्सरः सर्वेभ्यः सुखं प्रयच्छेत् इति सम्प्रार्थ्य अद्यतनविशेषकार्यक्रमे भवतां सर्वेषां हार्दं स्वागतं व्याहरामि। आदौ केरी संस्कृतकेन्द्रस्य कार्यकर्त्रीम् उषा भगिनीम् एकं गीतं गातुम् आह्वयामि। नमस्ते। सुरससुबोधा विश्वमनोज्ञा ललिता हृद्या रमणीया अमृतवाणी संस्कृतभाषा नैव क्लिष्टा न च कठिना नैव क्लिष्टा न च कठिना कविकोकिल वाल्मीकि विरचिता रामायण रमणीय कथा अतीव सरला मधुर मंजुला नैव क्लिष्टा न च कठिना नैव क्लिष्टा न च कठिना व्यास विरचिता गणेश लिखिता महाभारते पुण्यकथा कौरव पाण्डव संगरमथिता नैव क्लिष्टा न च कठिना नैव क्लिष्टा न च कठिना कुरुक्षेत्र समरांगण गीता विश्ववन्दिता भगवद्गीता अमृत मधुरा कर्म दीपिका नैव क्लिष्टा न च कठिना नैव क्लिष्टा न च कठिना कविकुल गुरु नवरसोन्मेषजा ऋतुरघुकुमार कविता विक्रम शाकुन्तल मालविका नैव क्लिष्टा न च कठिना नैव क्लिष्टा न च कठिना नैव क्लिष्टा न च कठिना। नमस्ते। धन्यवाद उषा भगिनी। अग्रे अद्यतन भाषणकार्यक्रमस्य वक्तुः परिचयं कारयितुं सैन् रेमॉन् संस्कृतकेन्द्रस्य कार्यकर्त्रीं प्रीतिभगिनीं निवेदयामि। नमो नमः। अस्माकं सौभाग्यं यत् अद्य संस्कृतभाषिकचिन्तनस्य विकासः पाणिनिश्च इत्येतं विषयम् अधिकृत्य अस्मान् बोधयितुं विश्वप्रसिद्धवैयाकरणः भाषाशास्त्रज्ञः प्राचार्यः माधव देशपाण्डे महोदयः समागतः अस्ति। माधव महोदयः 1946 तमे संवत्सरे महाराष्ट्रे पुणे-नगरे जनिं लेभे। पित्रा संस्कृताध्ययनाय प्रचोदितः असौ तिलक महाराष्ट्र विद्यापीठे संस्कृताध्ययनम् आरब्धवान्। 1962 तमे संवत्सरे शालान्तपरीक्षायां तेन जगन्नाथ शंकर शेठ संस्कृत शिष्यवृत्तिः अधिगता। ततः फर्ग्यूसन् महाविद्यालयात् 1966 तमे संवत्सरे संस्कृतविषये BA पदवी प्राप्ता। 1968 तमे संवत्सरे च पुणे विश्वविद्यालयात् MA पदवी च।
ततः फिलाडेल्फिया नगरम् आगत्य पेन्सिल्वेनिया विश्वविद्यालयात् तेन 1972 तमे वर्षे संस्कृतभाषाशास्त्रविषये PhD पदवी लब्धा। तस्मिन् एव वर्षे सः मिशिगन् विश्वविद्यालये संस्कृतप्राध्यापकपदे नियुक्तः। तत्र तेन 45 वर्षाणि यावत् संस्कृतभाषाशास्त्र तत्त्वज्ञानादिविषयाणाम् अध्यापनं कृतम्। बहवः शोधनिबन्धाः ग्रन्थाः च प्रकाशिताः। 2017 तमे वर्षे ततः निवृत्तः असौ अधुना कैलिफोर्निया राज्ये कैम्बेल् नगरे निवसन् अद्यापि कांश्चन छात्रान् व्याकरणन्यायादिविषयान् अध्यापयति। बहूनि संस्कृतकाव्यानि एतैः विरच्य प्रकाशितानि। अद्यापि प्रतिदिनं लिख्यन्ते प्रकाश्यन्ते च। नमस्कारः महोदय, भवतः हार्दं स्वागतं व्याहरामि। नमो नमः। अद्य संस्कृतभाषिकचिन्तनस्य विकासः पाणिनिश्च इति विषयम् अधिकृत्य किञ्चित् वक्तुकामोऽस्मि। संस्कृतभाषिकचिन्तनं नाम भाषाविषयकं चिन्तनं, तस्य विकासः वैदिककालम् आरभ्य कथं प्रवर्तितः तदहम् आदौ किञ्चित् दर्शयिष्यामि। तदुत्तरञ्च पाणिनेः व्याकरणस्य परिचयः दीयते अद्य। आदौ पाणिनिं वैयाकरणशिरोमणिं नमस्कृत्य वयम् आरभामहे। येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। इन्द्रश्चन्द्रः काशकृत्स्ना पिशली शकटायनः पाणिन्यमरजैनेन्द्र जयन्त्यष्टादि शाब्दिकाः। आदौ पाणिनिम् अहं नमस्करोमि। अत्र द्वितीये श्लोके अष्ट आदि शाब्दिकाः इति अष्टौ शाब्दिकाः अत्र निर्दिष्टाः। तेषु केचन पाणिनेः पूर्वकाले आसन्, केचन पाणिनेः उत्तरकाले आसन् इति वयं जानीमः। तत्र श्लोकस्य आदौ एव इन्द्रस्य निर्देशो वर्तते, इन्द्रः चन्द्रः इति। इन्द्रः नाम वैदिकवाङ्मये देवतारूपेण वयं तं पश्यामः। तस्य वैयाकरणत्वं कथम्? इन्द्रेण लिखितं व्याकरणं तु किमपि अद्य नोपलभ्यते। तथापि वैदिकवाङ्मये काचित् कथा वर्तते या इन्द्रस्य वैयाकरण आदिमं वैयाकरणस्वरूपं दर्शयति। तैत्तिरीयसंहितायां यजुर्वेदस्य इयं कथा वर्तते। तत्र इदमुच्यते, वाग्वै पराची अव्याकृता अवदत्। पुराकाले वाक् अव्याकृता आसीत्। अव्याकृता नाम तस्याः पदविभागो नासीत्, तत्र प्रकृतिप्रत्ययविभागश्च सोऽपि नासीत्। ते देवाः इन्द्रम् अब्रुवन्, इमां नो वाचं व्याकुरु। अत्र देवाः किं वदन्ति तत् अवलोकनीयम्। इमां नः वाचं, देवाः एवं वदन्ति, इयम् अस्माकमेव वाक्, किन्तु सा अद्यापि अव्याकृता। ताम् इमाम् अव्याकृतां वाचं हे इन्द्र त्वं व्याकुरु। व्याकुरु नाम अस्याः पदविभागं कुरु, अस्याः प्रकृतिप्रत्ययविभागं कुरु। व्याकुरु इति वि आकृ इति उपसर्गद्वयं तत्र वर्तते। अस्य अर्थः विश्लेषणं कुरु,
पद विभागं कुरु प्रकृति प्रत्यय विभागं कुरु। इन्द्रः किम् अकरोत्? ताम् इन्द्रः मध्यतः अवक्रम्य व्याकरोत्। द्वयोः पदयोर्मध्ये प्रविश्य इन्द्रः पदविभागम् अकरोत्। अन्यदपि अकरोत् इति वयं चिन्तयामः। प्रकृतिप्रत्ययविभागम् अकरोत् एवं मध्यतः अवक्रम्य व्याकरोत्। तस्मादियं व्याकृता वाग् उच्यते। तस्मात् कालात् इयं वाक् व्याकृता उच्यते। तस्याः विश्लेषणं वयं जानीमः, तस्याः व्याकरणं वयं जानीमः। तैत्तिरीयसंहिता वैदिकवाङ्मयस्य भागः। अस्य वैदिकवाङ्मयस्य कः कालः इति संक्षेपतः अहं कथयिष्यामि। प्राचीनपरम्परायां तु वैदिकवाङ्मयम् अनादि वर्तते, अनन्तं च वर्तते इति श्रद्धा। यदि सा श्रद्धा अस्माभिराश्रीयते तर्हि वैदिकवाङ्मयस्य कोऽपि कालो नास्ति, अकालकम् अनन्तम् एतद् वाङ्मयं। किन्तु आधुनिक ऐतिहासिकसरण्या यदा वयं चिन्तयामः तदा आधुनिकैः एतादृशी कालगणना क्रियते। क्रिस्तजन्मनः प्राक् 500+ वर्षाणि इति आरभ्य क्रिस्तकालात् प्राक् 500 वर्षाणि एवं 1,000 वर्षात्मकः कालः वैदिकवाङ्मयस्य इति आधुनिकैः अनुमानं क्रियते। तत्र पाणिनेः कः कालः? वैदिककालात् उत्तरं पाणिनेः कालः, किन्तु वैदिककालात् अनन्तरं तत्रैव पाणिनेः कालः दृश्यते। क्रिस्तकालात् प्राक् 500 वर्षाणि अयं पाणिनेः कालः प्रायशः। तदुत्तरं द्वितीयो वैयाकरणः कात्यायनः। तस्य कालः क्रिस्तकालात् शतकद्वयं प्राक् इति वयं जानीमः। पतञ्जलिः तृतीयः वैयाकरणः। तस्य कालः क्रिस्तकालात् 100 वर्षाणाम् इति वयं जानीमः। एवम् अत्र संस्कृतव्याकरणस्य मुनित्रयम् इति कथ्यते। पाणिनिम् आरभ्य पतञ्जलिं यावत् अत्र एतत् त्रिमुनिव्याकरणम् इति प्राचीनपद्धतिः। पाणिनेः प्राक् वैदिकवाङ्मये काश्चन भाषा विषयिण्यः कल्पनाः अवलोक्यन्ते। तत्र आदौ अक्षरकल्पना वर्तते। अक्षरं नाम न वर्णाः, न क ख ग घ अ आ इ इति वर्णाः, किन्तु वयं शृणुमः गायत्री छन्दसि अष्टाक्षरा त्रिपदा गायत्री प्रतिपादं। गायत्री छन्दसः 8 अक्षराणि भवन्ति। 8 अक्षराणि यथा तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि, भर्गो देवस्य धीमहि, अत्र 8 अक्षराणि। एवं अक्षराणां गणना आरभ्यते। अक्षरम् इति संज्ञापि तत्र वर्तते। अपरञ्च शौनकीय अथर्ववेदस्य आरम्भे एव वयं शृणुमः ये त्रिशब्दाः पर्यन्ति विश्वा भूतानि बिभ्रतः। केचन त्रिशब्दाः सन्ति। त्रिशब्दाः नाम त्रिवारं सप्त इति गणना क्रियते। 21 संख्याकाः। केचन विश्वारूपाणि बिभ्रतः, सर्वाणि रूपाणि धारयन्ति। के एते त्रिशब्दाः इत्यत्र टीकाकाराणां केषाञ्चन आधुनिकानां च इयं कल्पना यत् संस्कृतभाषायाः एते 21 वर्णाः सन्ति। कथम् एते 21 वर्णाः? अत्र कथ्यते 8 स्वराः क च ट त प, तदुत्तरं यरलव शशसः
इति मिलित्वा 21 वर्णाः भवन्ति। तेषाम् अत्र निर्देशः इति केषाञ्चित् मतम्। अयमेव अर्थः अस्याः रुचः स्यात् इति सर्वथा वक्तुं न शक्यते। वैदिकशब्दानां व्युत्पत्तिप्रयासः अपि वैदिकवाङ्मये एव आरभ्यते। तत् अत्र एकम् उदाहरणम् अहं दर्शयिष्यामि। रुद्रशब्दो वर्तते, देवतायाः नाम एतत्। रुद्रशब्दस्य व्युत्पत्तिः का? तत् वैदिकवाङ्मये वयम् एतत् शृणुमः। यत् अरोधीत् तत् रुद्रस्य रुद्रत्वम्। अयं रुद्रः अरोधीत्, ततः सः रुद्रः इति अभिधीयते। एवं रुद्रशब्दस्य रुद् धातुना सम्बन्धः अनुमीयते वैदिकवाङ्मये एव। अथ अपरञ्च वैदिकवाङ्मये अवलोक्यते संस्कृतभाषायाः वर्णानां विभागः कथं क्रियते। तत्र उपनिषत्सु क्वचित् एतद् अवलोक्यते। स्वराः भवन्ति, स्पर्शाः भवन्ति, उष्माणश्च भवन्ति। अ इ उ इत्यादयः स्वराः, क च ट त प इत्यादयः स्पर्शाः। भट्टोजी दीक्षितः ब्रूते कादयः मावसानाः स्पर्शाः इति सः ब्रूते। उष्माणः श श सः विसर्गः इत्येते उष्माणः भवन्ति। एवं उपनिषत्सु एव स्वरसंज्ञा वर्तते, स्पर्शसंज्ञा वर्तते, ऊष्मसंज्ञा अपि वर्तते। तत्रैव वैदिकवाङ्मये वयं क्वचित् शृणुमः, कश्चित् आचार्यः ब्रूते चतुर्थोऽपि वर्णविभागः अस्ति, यरलवाः अन्तस्थाः भवन्ति। किन्तु अन्यः ब्रूते त्रयन्तु एव नः एतत् प्रोक्तम्। अस्माकम् आचार्येण त्रयमेव प्रोक्तं, स्वराः स्पर्शाः उष्माणः इति त्रयमेव अस्माकम् आचार्येण कथितम्। अपरः ब्रूते न तथा, अन्तस्थाः अपि भवन्ति, यरलवाः अपि भवन्ति, तेषामपि वर्णेषु गणना कर्तव्या। वैदिक पठनपरम्परायामपि काश्चन भाषा विश्लेषणकल्पना वर्तते। वेदसंहितापाठः कथं गीयते? ऋग्वेदस्य आदौ एतत् श्रूयते। अग्निमीळे पुरोहितं यज्ञस्य देवमृत्युजं होतारं रत्नधातमम्। संहितापाठे अग्निमीळे पुरोहितं यज्ञस्य देवमृत्युजं सर्वं सन्धिं कृत्वा कुत्रापि मध्ये विरामो नास्ति। तस्मात् इयं संहिता इति उच्यते। संहितापाठः अयं यत्र मध्ये विरामो नास्ति। किन्तु शाकल्यादिभिः आचार्यैः एतासां संहितानां पदपाठाः विनिर्मिताः। पदपाठे किम् अवलोक्यते? पदानां पदेभ्यो विभाजनं क्रियते। क्वचित् सामासिकपदानाम् अपि विभाजनं तत्र क्रियते। अग्निमीळे पुरोहितम् इत्यस्य अयं पदपाठः अवलोक्यताम्। अग्निम् ईळे पुरहितं, पुराहितम् इति सामासिकपदस्यापि विभाजनं तत्र पदपाठे अवलोक्यते। चत्वारो वेदाः भवन्ति, ऋग्वेदः, यजुर्वेदः, सामवेदः, अथर्ववेदः इति। एतेषां सर्वेषां वेदानां शाखाः भवन्ति। ऋग्वेदस्य अधुना 3 शाखाः उपलभ्यन्ते, यजुर्वेदस्य भूयसीः शाखाः उपलभ्यन्ते, सामवेदस्यापि अथर्ववेदस्यापि। प्रायः प्रतिशाखं कश्चित् ग्रन्थो वर्तते, प्रातिशाख्य संज्ञकः। प्रातिशाख्येषु
किम् अवलोक्यते? एते प्रायशः ध्वनिशास्त्रीयाः पठनशास्त्रीयाः च ग्रन्थाः। अस्य वेदस्य अस्यां शाखायां के वर्णविशेषाः भवन्ति ये अन्यत्र न सन्ति। अस्याः शाखायाः पठने के विशेषाः, अस्याः शाखायाः पदपाठे के विशेषाः, क्वचित् क्रमपाठे के विशेषाः इत्यपि दर्शितम्। अस्यां शाखायां कानि छन्दांसि प्रयुक्तानि तेषां वर्णनम्, अत्र उच्चारणदोषाः कथं भवन्ति, एतत् सर्वं प्रातिशाख्येषु वर्णितं भवति। उच्चारणं प्रतिवर्णं कथं करणीयम् इति सर्वम् अत्र वर्णितं भवति। किन्तु प्रातिशाख्यानि शाखासम्बद्धानि भवन्ति। तथैव भूयसीः शिक्षाः, शिक्षाग्रन्थाः भूयांसः उपलभ्यन्ते। एतेषु शिक्षाग्रन्थेषु अपि ध्वनिविशेषाः, सन्धिविशेषाः, पठनपरम्पराविशेषाः एतत् सर्वं चिन्त्यते, यथा तत् प्रातिशाख्येषु अपि चिन्त्यते। पाणिनेः प्रायः समकालीनः यास्कः नाम कश्चिदाचार्यः आसीत्। तेन निरुक्तम् इति शास्त्रं प्रणीतम्। अस्मिन् निरुक्तशास्त्रे शब्दानां निर्वचनं प्रदर्शितं। निर्वचनं नाम प्रकृतिप्रत्ययविभागः, शब्दानाम् अवयवविभागः कथं करणीयः इति यास्काचार्येण प्रदर्शितम्। अत्र यास्काचार्यस्य व्युत्पत्तिविषये किञ्चित् विशिष्टं मतम् अवलोक्यते। यास्काचार्यः कथयति, नामानि आख्यातजानि इति नैरुक्तसमयः। नैरुक्ताः वदन्ति सर्वाणि नामानि आख्यातजानि नाम धातुजानि भवन्ति। यथा वयं जानीमः, गतिः इति शब्दे गम् इति धातुः, कर्तृ कर्ता इति शब्दे कृ इति धातुः। नैरुक्ताः वदन्ति प्रत्येकं प्रतिनाम्नि कश्चित् धातुः वर्तते, प्रत्ययश्च वर्तते, एवं नामानि आख्यातजानि। अन्यस्यापि मतं तत्र निर्दिष्टं। गार्ग्यः ब्रूते न सर्वाणि नामानि आख्यातजानि, कानिचित् एव आख्यातजानि, न सर्वाणि। पाणिनेः अपि तादृशमेव मतम् आसीत् इति टीकाकाराः कथयन्ति। यास्केन किम् अन्यत् कथितं? पदचातुर्विध्यं यास्केन दर्शितं। किमेतत् पदचातुर्विध्यं? नामानि भवन्ति, आख्यातानि भवन्ति, उपसर्गाः, निपाताश्च इति पदानां चातुर्विध्यं भवति इति यास्केन दर्शितम्। प्रायशः सर्वाणि प्रातिशाख्यानि भूयस्याः शिक्षाग्रन्थाश्च, भूयस्याः शिक्षाः वैदिकशाखासम्बद्धाः भवन्ति। किन्तु पाणिनेः व्याकरणं तत्र कश्चित् विशेषो वर्तते। पाणिनेर्व्याकरणं लौकिकानां वैदिकानां च शब्दानाम् अनुशासनं भवति इति पतञ्जलिः कथयति। पतञ्जलिरिदं वाक्यं महाभाष्ये वयं तत् पश्यामः। सर्ववेदपारिषदं हि इदं शास्त्रम् इति। वेदानां परिषदानां शाखाः भवन्ति, तासां सर्वासां शाखानां तत्र अन्तर्भावो भवति पाणिनेर्व्याकरणे। किन्तु अयमपि विशेषः, अत्र लौकिक्याः भाषायाः अपि वर्णनं पाणिनिना क्रियते। भाषाशब्देन सः लौकिकभाषां निर्दिशति। अस्याः लौकिकभाषायाः देशभेदाः दृश्यन्ते,
संस्कृतस्य कालभेदानां छन्दः, छन्दोभाषा, लौकिकी भाषा इति महान् कश्चित् कालभेदोऽपि वर्तते अस्मिन् व्याकरणे। पाणिनेर्व्याकरणे पूर्वेषां 9 आचार्याणां निर्देशो वर्तते। तेषां नामानि वयं जानीमः, सूत्रेषु एतानि नामानि श्रूयन्ते। आपिशलिः, गार्ग्यः, काश्यपः, सेनकः, शाकल्यः, गालवः, शाकटायनः, भारद्वाजः, स्फोटायनः एतेषां नामानि वयं तत्र अवलोकयामः। किन्तु क्वचित् सूत्रे सामान्यतः आचार्य इति निर्देशोऽपि वर्तते। तत्र एकं सूत्रं वर्तते, आचार्याणाम् इति एकं सूत्रं, तत्र केवलम् आचार्याणाम् इति निर्देशो वर्तते। एतेषां पूर्वेषां वैयाकरणानां ग्रन्थाः प्रायशः सर्वे विनष्टाः। कानिचन सूत्राणि क्वचित् उपलभ्यन्ते, तैः टीकाकारैः यत्र तत्र निर्दिश्यन्ते। एतत्तु वयं जानीमः यत् पाणिनिः न आदिमः वैयाकरणः, किन्तु पाणिनेः पूर्वमपि प्रदीर्घा महती व्याकरणपरम्परा प्रचलिता आसीत्। अत्र अस्मिन् चित्रे वयं पश्यामः, पाणिनिः उपविश्य व्याकरणं लिखन् अवलोक्यते। एतत् चित्रं पतञ्जलेः महामुनेः वैयाकरणस्य, सः शेषदेवतायाः अवतारः इति प्राचीना श्रद्धा वर्तते। पाणिनिः, तदुत्तरं कात्यायनः, अनन्तरं पतञ्जलिः। तत्र पाणिनीयपरम्परा मन्यते उत्तरोत्तरं मुनीनां प्रामाण्यं वर्धते इति। एवं पतञ्जलेः सर्वाधिकं प्रामाण्यम् अस्यां परम्परायां स्वीक्रियते। एवमयं पतञ्जलिः तस्य प्रामाण्यम् अनुसृत्य उत्तरकालीनाः टीकाकाराः व्याकरणं रचयन्ति, सूत्राणाम् अर्थं दर्शयन्ति। अस्याम् अष्टाध्याय्यां लिपिशब्दस्य निर्देशो वर्तते, किन्तु कायं लिपिः इति तु वयं न जानीमः। अष्टाध्याय्यां यवनी शब्दस्य सिद्धिर्वर्तते, यवनानि इति शब्दस्यापि सिद्धिर्वर्तते। यवन शब्दस्य अर्थः आधुनिके काले वयं जानीमः, ग्रीक जनाः ये तत्र समीपे आसन् तेषां निर्देशः यवन शब्देन क्रियते स्म। कात्यायन ब्रूते यवनानि शब्दः यवन लिपिं दर्शयति। एवं एतत् सम्भवति यत् पाणिनिः यवन लिपिमपि जानाति स्म। तस्मिन् काले पाणिनेः यत् निवासस्थानं, स ग्रामः शलातुरग्रामः गान्धारदेशे आसीत्। सम्प्रति वयं जानीमः पेशावर नगरस्य समीपे अयं शलातुरग्रामः आसीत्। तत्र गान्धारप्रदेशः प्राचीनपारसीकानां साम्राज्यस्य कश्चित् अंशः आसीत् कञ्चित् कालं यावत्। तस्मात् तत्र पारसीकानां भाषा अपि प्रचलति स्म, ग्रीक भाषा अपि प्रचलति स्म, अरमेयिक भाषा अपि तदानीं तत्र प्रचलति स्म। तत्र वसन्तो जनाः प्राकृतभाषां, केचित् संस्कृतम् अपि भाषन्ते स्म। किन्तु तत्र ग्रीक लिपेः प्रचारः आसीत्, अरमेयिक लिपेः प्रचारः आसीत् इति वयम् अशोकस्य सम्राजा शिलालेखान् दृष्ट्वा वयं जानीमः। किन्तु पाणिनेः काले ब्राह्मी लिपिर् आसीत् न वा, खरोष्ठी लिपि आसीत् न वा इति वयं न जानीमः। तत्र किमपि साधनं नास्ति। किन्तु पाणिनिः लिपिं जानाति इति तु सर्वथा सुनिश्चितम्।
एतदेकं पुराणं मुद्रितपुस्तकं पाणिनिव्याकरणस्य। आधुनिकाः वैयाकरणाः भाषा वैज्ञानिकाः अपि पाणिनिं प्रशंसन्ति। लेनर्ड् ब्लूमफील्ड् इत्ययं प्रसिद्धः अमेरिकीयः भाषाशास्त्रज्ञः, सः पाणिनिम् एवं प्रशंसति। मोन्युमेण्टल् वर्क् आफ् ह्यूमन् इण्टेलिजेन्स् इति सः अष्टाध्याय्याः प्रशंसां करोति। अन्यः साम्प्रतिकः आधुनिकः महाभाषाशास्त्रज्ञः चाम्स्की महोदयः, येन ट्रान्स्फर्मेशनल् लिङ्ग्विस्टिक्स् इति नूतना पद्धतिः प्रवर्तिता, सः अपि पाणिनिं प्रशंसति। आधुनिकभाषाशास्त्रस्य सर्वासु शाखासु पाणिनेः व्याकरणेन किमपि सादृश्यं यत्र तत्र अवलोक्यते, न तु सर्वथा साम्यं, किन्तु आधुनिकाः अपि पाणिनिं महावैयाकरणं नमस्कृत्य स्वीयं भाषाशास्त्रं प्रवर्तयन्ति इति वयम् अवलोकयामः। कानिचन आधुनिकानि भाषान्तरितानि अत्र दृश्यन्ते। अयम् अनुवादः अष्टाध्यायी आफ् पाणिनि श्रीमता सुमित्रा मंगेश कत्रे इति एतैः विरचितः। अयम् अन्यः पञ्चखण्डात्मकः अनुवादः श्रीमता रमानाथ शर्मणा प्रणीतः। अतीव उपयुक्ताः एतादृश अनुवादाः पाणिनेः वसतिस्थानं कुत्र आसीत् तत् अत्र चित्रे वयं पश्यामः। अत्र यः बाणः अवलोक्यते सः पाणिनेः निवासस्थानं दर्शयति। पेशावर नगरसमीपे शलातुरः इति ग्रामः आसीत्। एवं पाणिनिः शालातुरीयः इति वर्ण्यते। अत्र पारसिकानां प्राचीनसाम्राज्यं वयं पश्यामः। तस्य सीमारेषा अत्र या वर्तते, तस्यां प्राचीन भारतस्यापि कश्चित् अंशः तत्र अवलोक्यते। सिन्धु नदी समीपे कश्चित् प्रदेशः, सः प्राचीन पारसीक साम्राज्यस्य खण्डः आसीत्। तत्रैव अयं शलातुरग्रामः आसीत् इति वयं जानीमः। अयम् अत्र शलातुरग्रामः पाकिस्तान देशस्य एतत् चित्रं। तत्र पेशावर इस्लामाबाद इति नगरद्वयस्य मध्ये अयं शलातुरग्रामः। तस्य आधुनिकं नाम छोटा लाहौर इति वर्तते। पाणिनिः उदीच्यः इति वयं वक्तुं शक्नुमः, किन्तु सः मध्यदेशीयामपि भाषां जानाति, प्राच्यदेशीयामपि भाषां जानाति। तासां विशेषान् अपि सः स्वीये व्याकरणे प्रदर्शयति। अस्य व्याकरणस्य किं स्वरूपम् इति संक्षेपतः वयं पश्यामः। अस्मिन् व्याकरणे 8 अध्यायाः भवन्ति, तस्मात् अष्टाध्यायी इति नाम प्रवर्तते। प्रत्येकस्मिन् अध्याये 4 पादाः भवन्ति। एतत् अष्टाध्याय्याः स्वरूपम्। अस्मिन् व्याकरणे प्रायशः 4,000 संख्याकानि व्याकरणसूत्राणि वर्तन्ते। तत्रापि व्याकरणस्य आदौ एव शिवसूत्राणि 14 शिवसूत्राणि पठ्यन्ते। इयं पाणिनीयानां श्रद्धा वर्तते यत् एतानि 14 शिवसूत्राणि
शिवस्य प्रसादात् पाणिनिना लब्धानि तानि शिवसूत्राणि वयम् अग्रे अवलोकयिष्यामः। अस्य व्याकरणस्य कानिचित् परिशिष्टानि वर्तन्ते, तान्यपि पाणिनिनैव रचितानि इति श्रद्धा वर्तते। धातुपाठः यत्र सर्वेषां धातूनां परिगणनं क्रियते। भूसत्तायाम् इति आरभ्य एते धातवः पठ्यन्ते। तत्र गणपाठः वर्तते। केचन शब्दाः अत्र गणेषु एकत्रीकृताः गणेन गणस्य आदिशब्देन निर्दिश्यन्ते। यथा सर्वादीनि सर्वनामानि सर्वादिगणः वर्तते, चादयः इति चादिगणः वर्तते। एवं भूयांसः गणाः अत्र परिशिष्टरूपेण पाणिनिना सङ्कलिताः। वर्णस्वरूपवर्णनाय पाणिनिना काचित् शिक्षा प्रणीता, सा पाणिनीय शिक्षा इति नाम्ना प्रचलति। शाकटायनेन प्रणीतानि उणादिसूत्राणि अपि अष्टाध्याय्याः परिशिष्टरूपेण गण्यन्ते। अत्र उणादिसूत्रेषु येषां शब्दानां व्युत्पत्तिः पाणिनिना न दर्शिता, तेषामपि व्युत्पत्तिः प्रकृतिप्रत्ययविभागः शाकटायनेन प्रदर्शितः। अन्यत् परिशिष्टं फिट् सूत्राणि इति वर्तते, तत् शान्तनवेन आचार्येण प्रणीतम्। अत्र पदानां स्वरविषयिणी चिन्ता क्रियते। अन्यदपि एकं परिशिष्टम् अत्र मया न लिखितं, तत्र लिङ्गानुशासनं, तदपि पाणिनीयं लिङ्गानुशासनम् इति प्रसिद्धं, तदपि परिशिष्टरूपेण गण्यते। शिवसूत्राणि 14 शिवस्य प्रसादात् लब्धानि। शिवः यदा ताण्डवनृत्यम् अकरोत् तदा डमरुनादम् अकरोत्। तस्य 14 नादाः डमरुनादाः, तेभ्यः पाणिनिना एतानि सूत्राणि अवगतानि, तस्मात् एतानि शिवसूत्राणि अथवा माहेश्वरसूत्राणि इति वर्ण्यन्ते। अधुना कानि एतानि शिवसूत्राणि इति संक्षेपतः वयम् अवलोकयामः। 14 सूत्राणि एतानि, यत्र स्वराणां गणना, व्यञ्जनानां च गणना क्रियते। ऐ उन्, ऋलुक्, ए ओङ्, ऐ औच्, हयवरट्, लन्, ञमगणनं, झभय, घड़धश, जबगड़धश, खप छठत चटतव, कपय, शशसर, हल इति 14 शिवसूत्राणि अथवा माहेश्वरसूत्राणि इति कथ्यन्ते। तानि प्रत्याहारसूत्राणि इत्यपि वयं शृणुमः। प्रत्याहार शब्दस्य कः अर्थः? प्रत्याहार शब्दस्य संक्षेपः इति अर्थः। अत्र कानिचन उदाहरणानि अहं दर्शयिष्यामि। अत्र अवलोक्यताम् ऐ उन् इत्यत्र अ इ उ इति गणना क्रियते, किन्तु नकारः अत्र न गण्यते। नकारस्य किं प्रयोजनम् इति वयम् अग्रे पश्यामः। तद्वदेव रुलु इति गणना क इति तत्र न गण्यते। अत्र नकारः, ककारः, ङकारः, ऐऔच् इति चकार, अन्ते यानि व्यञ्जनानि भवन्ति तानि इत् संज्ञकानि अथवा अनुबन्ध संज्ञकानि भवन्ति। तेषां किं प्रयोजनं तत् अहं संक्षेपतः कथयिष्यामि। अत्र अवलोक्यताम्। अक् इति
कश्चिदस्य प्रत्याहारः सूत्रेषु प्रयुक्तः। अक् नाम किम्? ऐ उण् इत्यत्र अकारम् आरभ्य ऋलुक् इत्यत्र ककार पर्यन्तं ये वर्णाः परिगणिताः तेषाम् अन्तर्भावः अक् इति प्रत्याहारे भवति। अ इ उ ऋलु, अक् नाम अ इ उ ऋलु। अच् इति अपरः प्रत्याहारः। अकारम् आरभ्य अयौच् इत्यत्र यः चकारः तावत् पर्यन्तं सर्वे स्वराः अत्र अन्तर्भवन्ति। अ इ उ ऋलु ए ओ ऐ औ इति सर्वे अच् इत्यत्र अन्तर्भवन्ति। हल् इत्यत्र हयवरट् इत्यत्र यः हकारः ततः आरभ्य हल् इति यत् अन्तिमं शिवसूत्रं तत्र यः लकारः तावत् पर्यन्तं सर्वाणि व्यञ्जनानि अत्र अन्तर्भवन्ति हल् इति प्रत्याहारे। एवं प्रत्याहाराणां कानिचन एतानि उदाहरणानि। अत्र अन्यान्यपि उदाहरणानि कानिचित् वर्तन्ते, तत्र उदाहरणद्वयम् अहं दर्शयिष्यामि। सुप् इति प्रत्याहारो वर्तते, तिङ् इत्यपि प्रत्याहारो वर्तते। पदं नाम किं? पाणिनिः कथयति सुप् तिङ् अन्तं पदम्। सुप् प्रत्ययान्तं तिङ् प्रत्ययान्तं च यत् तत् पदं भवति। सुप् नाम किम्? विभक्ति प्रत्ययानाम् अत्र गणना क्रियते एकस्मिन् सूत्रे। सु इति आरभ्य सु औजस् अमौट्शस् टाभ्यां भिस् ङेभ्यां भ्यस् घसिभ्यां भ्यस् घसोसां ङ्योस् सुप्। एतत् अति लम्बायमानं सूत्रं। तत् सु इति आरभ्य अन्ते पकारो वर्तते। सर्वेषां प्रत्ययानाम् अन्तर्भावः सुप् इति प्रत्याहारे भवति। तद्वदेव तिङ् इति प्रत्याहारे यैः प्रत्ययैः क्रियापदानि साध्यन्ते। गच्छामि, गच्छावः, गच्छामः, अत्र मी वा मा ति ता अन्ति एतेषां प्रत्ययानां परिगणनम् एकस्मिन् सूत्रे क्रियते। तत् ति इति आरब्धं तिप्तस्जिसिप्थस्थमिवस्मस् तान् जथा साथां ध्वमिड् महि महिङ्। अत्र ति इति आरम्भः ङ ङकारः अन्ते तिङ् इति प्रत्याहारः यत्र एतेषां सर्वेषां प्रत्ययानां समावेशो भवति। एवं तिङ् अन्तं पदं सुप् अन्तं पदम् इति उच्यते। अस्मिन् व्याकरणे विभक्तीनाम् अपि केचन पारिभाषिकाः अर्थाः भवन्ति। तत्र उदाहरणमात्रम् अहं दर्शयिष्यामि। तत्र एकं सूत्रं वर्तते, तस्मात् इति उत्तरस्य। यदि किञ्चित् पदं पञ्चम्यां निर्दिश्यते तर्हि तस्मिन् सूत्रे निर्दिष्टं कार्यं तस्मात् उत्तरस्य भवति। तस्मिन् इति निर्दिष्टे पूर्वस्य। यदि किञ्चित् पदं सप्तमी विभक्तौ वर्तते तर्हि यत् कार्यं तत्र सूत्रे निर्दिष्टं तत् तस्मात् पूर्वस्य भवति। यदि किञ्चित् पदं षष्ठी विभक्तौ निर्दिष्टं तर्हि तस्य स्थाने किमपि कार्यं भवति। यदि किञ्चित् प्रथमा विभक्तौ निर्दिष्टं तर्हि तत् कार्यं क्रियते, सः आदेशः क्रियते, सः प्रत्ययः क्रियते। एवं तत् किमपि प्रत्ययरूपम् आदेशरूपं वा किमपि क्वचित् प्रविश्यते प्रक्रियायाम्। अत्र सूत्रस्य कीदृशं स्वरूपं, तस्य अर्थः कथं ज्ञायते, कथं क्रियते, अस्य एकम् उदाहरणम् अत्र अहं दर्शयिष्यामि।
इदं प्रसिद्धं सूत्रम् इको यणचि। परीक्षायाम् आचार्यः छात्रं पृच्छति, नदी अत्र सन्धिः क्रियताम्। छात्रः उत्तरं ददाति, सुगमम् एतत्, नद्यत्र इति सन्धिर्भवति। आचार्यः ब्रूते, साधु साधु, अधुना कथय केन सूत्रेण अयं सन्धिर्भवति। शिष्यो ब्रूते, नाहं जानामि गुरो, भवान् एव कथयतु। गुरु कथयति, इको यणचि इति सूत्रेण अत्र सन्धिर्भवति। इको यणचि नाम किम्? अत्र पदत्रयं वर्तते, इकः यण् अचि पदत्रयम् अत्र वर्तते। इकः इति इक् इत्यस्य षष्ठी एकवचनम्। इकः नाम इक्, इकः स्थाने, इकः स्थाने। यण् इति प्रथमान्तं, यण् भवति इति आदेशः, यण् इति आदेशः भवति। क्व भवति, कदा भवति? अचि, अच् नाम सर्वे स्वराः। अचि परतः, यदा कश्चित् स्वरः परतः भवति तदा इकः स्थाने यण् इति आदेशो भवति। अवलोक्यताम्, इक् इति प्रत्याहारस्य का अर्थः? इ उरुलु, एतेषां स्थाने यण् भवति। यण् इति प्रत्याहारः यवरल इति अत्र अन्तर्भवति। इ उरुलु इति एतेषां स्थाने क्रमेण यवरल इति आदेशाः भवन्ति। कदा भवन्ति? अचि परतः। अच् इत्यत्र किम् अन्तर्भवति? अ इ उरु लु एओ अयौ, सर्वे स्वराः अत्र अन्तर्भवन्ति। अत्र नदी, अत्र उदाहरणे नदी इति दीर्घः इकारः। कश्चित् पृच्छति, अत्र एवुरुलु इति ह्रस्वः एव अन्तर्भवति, दीर्घस्य कथम् अन्तर्भावः स्यात्? तदपि पाणिनिना निर्दिष्टं यत् ह्रस्वः इकारः अत्र सर्वान् इकारभेदान्, 18 भेदाः भवन्ति। ह्रस्व दीर्घ प्लुत इति भेदत्रयम्, अनुनासिक अननुनासिक इति भेदद्वयम्, उदात्त अनुदात्त स्वरित इति भेदत्रयम्। सर्वं मिलित्वा 18 भेदाः भवन्ति इकारस्य अकारस्य। एवं सर्वेषां ह्रस्वेन समावेशः क्रियते। तुल्यास्य प्रयत्नं सवर्णम् इति सवर्णसंज्ञायाः व्याख्या अस्ति। ह्रस्वः इकारः 18 सवर्णान् गृह्णाति। एवं इको यणचि इति सूत्रस्य ईदृशः अर्थः क्रियते। अस्मिन् व्याकरणे काश्चन संकल्पनाः सन्ति, ताः अत्र दर्शयाम्यहम्। प्रातिपदिकानि कानिचित् अव्युत्पन्नानि भवन्ति इति पाणिनिः मन्यते, कानिचित् व्युत्पन्नानि भवन्ति। व्युत्पन्नानि नाम यत्र अवयव विभागो वर्तते, तत्र कृदन्ताः भवन्ति, तद्धितान्ताः शब्दाः भवन्ति, सामासिकाश्च शब्दाः भवन्ति। धातवः अपि तत्रापि अनेके प्रकाराः भवन्ति। केचन धातुपाठे निर्दिष्टाः, केचन साधिताः धातवः, यथा पुत्रीयति, गरुडायते, चिकीर्षति, एते साधिताः धातवः भवन्ति। प्रत्ययानां वैविध्यं वर्तते। कृत् प्रत्यया, तिङ् सुप्, समासान्ताः, स्त्री प्रत्ययाः, एवं प्रत्ययानामपि अनेके प्रकाराः भवन्ति। नाम्नां समासकरणं कथं कर्तव्यं, तिङन्तसिद्धिः कथं कर्तव्या, विभक्तिरूपाणि कथं साधनीयानि, प्रतिपदं प्रत्यक्षरं संस्कृतभाषायां स्वराः भवन्ति, उदात्त अनुदात्त
स्वरितरूपाः तेषामपि सिद्धिः कथं करणीया इति अष्टाध्याय्यां प्रदर्शितम्। सूत्राणां विविधाः प्रकाराः भवन्ति, तत् संक्षेपतः अत्र निर्दिश्यते। कानिचित् सूत्राणि संज्ञासूत्राणि भवन्ति, यथा वृद्धिर् आदैच्, अत्र वृद्धिसंज्ञा विधीयते आद् ऐच्, एतेषां वर्णानां वृद्धिः इति संज्ञा भवति। तथा अर्थवत् अधातुः अप्रत्ययः प्रातिपदिकम् इति प्रातिपदिकसंज्ञा विधीयते। सुप्तिङन्तं पदम् इति पदसंज्ञा विधीयते। अत्र बहूनि संज्ञासूत्राणि अस्मिन् व्याकरणे भवन्ति। कानिचित् सूत्राणि परिभाषासूत्राणि भवन्ति। सूत्राणाम् अर्थः कथं करणीयः, मया कानिचित् सूत्राणि निर्दिष्टानि। तस्मिन् इति निर्दिष्टे पूर्वस्य, तस्मादिति उत्तरस्य, एतादृशानि सूत्राणि परिभाषासूत्राणि भवन्ति। कानिचित् सूत्राणि विधिसूत्राणि भवन्ति। किञ्चित् विधीयते, आदेशः विधीयते, प्रत्ययः विधीयते, सूत्रेण अत्र विधानं क्रियते। यथा इको यणच् इत्येव सूत्रम्, अत्र आदेशः यण् इति आदेशः विधीयते। नियमसूत्राणि, कानिचित् सूत्राणि कथयन्ति अत्रैव एतत् कार्यं कर्तव्यं, न अन्यत्र, तत् नियमशब्देन निर्दिश्यते। प्रतिषेधसूत्राणि, अस्मिन् विषये एतत् सूत्रं मा प्रवर्तताम् इति निषेधः क्रियते। क्वचित् उत्सर्गसूत्रं, क्वचित् अपवादसूत्रं भवति। उत्सर्गो नाम सामान्यसूत्रम्, अपवादसूत्रं नाम तत्रापि स्वल्पी विषये किमपि अन्यदेव कार्यं कर्तव्यं, सः अपवादो भवति। कानिचित् सूत्राणि अधिकारसूत्राणि भवन्ति, नाम सः शब्दः बहुषु उत्तरसूत्रेषु अनुवर्तते। यथा संहितायाम् इति अधिकारः, प्रत्ययः इति अधिकारः, धातोः इति अधिकारः, एवं बहूनि अधिकारसूत्राणि भवन्ति। पाणिनीयव्याकरणे पदानाम् अनुवृत्तिर्भवति। अनुवृत्तिः नाम किम्? पूर्वसूत्रेभ्यः पदानि उत्तरसूत्रेषु अनुवर्तन्ते। अस्य इदं लौकिकम् उदाहरणम् अवलोक्यताम्। कश्चित् ब्रूते देवदत्तो गच्छति। आम् जानाम्यहं, देवदत्तो गच्छति। तदनन्तरं स ब्रूते सीता च, तेन उक्तं सीता च, शब्दद्वयमेव तत्र, सीता च इति। कथमहं जानामि सीता च इत्यस्य कः अर्थः? किन्तु यदा देवदत्तो गच्छति इत्यस्य अनन्तरं सीता च इति उच्यते, तदा गच्छति इति पदम् अनुवर्तते। सीता च गच्छति, यद्यपि तस्य उच्चारणं नास्ति, केवलं सीता च इत्येव कथ्यते। तदनन्तरं सूत्रं न गोविन्दः, प्रतिषेधः क्रियते। गच्छति इति अनुवर्तते, किन्तु न गच्छति इत्यर्थः न शब्देन तत्र निर्दिष्ट। एवं सूत्राणां रचना अष्टाध्याय्याम् एतादृशी वर्तते। सूत्रार्थपरिज्ञानाय सूत्रे प्रयुक्तानां शब्दानाम्, अनुवृत्तानां शब्दानाम्, अधिकाराणां, परिभाषाणां च अयं सर्वः सर्वाङ्गीणः विचारः कर्तव्यो भवति। एवं कृते सूत्रस्य शरीरं संक्षिप्तं भवति, तत्र विस्तारो नास्ति। सूत्रस्य लक्षणं क्रियते अल्पाक्षरम् असन्दिग्धं सारवत्
विश्वतोमुखम् अस्तोभम् अनवद्यं च सूत्रं सूत्रविदो विदुः। प्रामुख्येन अल्पाक्षरं सूत्रं भवतु। इको यणचि इत्येतत् अल्पाक्षरं वर्तते। बहूनि सूत्राणि भवन्ति। ङिच्च ङिच्च नाम किम्? तत्र अनुवृत्तिः अपेक्षते, परिभाषा अपेक्षन्ते, सर्वं तत्र आनीय अस्य सूत्रस्य अर्थः क्रियते। अन्यथा केवलं ङिच्च इत्यस्य अर्थः न सम्भवति, अर्थज्ञानं न सम्भवति। व्याकरणे कारकाणाम् अपि व्यवस्था दर्शिता वर्तते। कारकाणां व्यवस्था नाम किम्? अत्र विभागद्वयं वर्तते। कारकसंज्ञाः क्रियन्ते यथा कर्तृ कर्म करण अपादान संप्रदान अधिकरणात् एताः कारकसंज्ञाः भवन्ति। कस्यापि क्रियायाः निष्पत्त्यर्थं कारकाणाम् आवश्यकता भवति। यदि वयं ब्रूमः पचति, कर्तारं विना पाकक्रिया न सम्भवति। ओदनादि तत्र कर्म आवश्यकम्, अन्यथा देवदत्तः किं कुर्यात्? ओदनं तत्र अवश्य ओदनः यदि स्यात् तर्हि देवदत्त ओदनं पचति। तत्र यदि वह्निः काष्ठानि एतत् न स्यात् तर्हि पाकक्रिया न सम्भवेत्। तत्र करणत्वेन केषाञ्चित् कारकाणाम् अन्वयो भवति। सा कुत्र कुत्र पचति? गृहे पचति, अधिकरणं तत्र आवश्यकम्। एवं एतानि सर्वाणि कारकाणि तेषां लक्षणानि अष्टाध्याय्यां प्रदत्तानि पाणिनिना। तदुत्तरं पाणिनिः ब्रूते कर्मणि द्वितीया। देवदत्तः गृहं गच्छति। गृहम् इत्यस्य द्वितीया कथं भवति? कर्मणि द्वितीया। देवदत्तेन फलं खाद्यते। देवदत्तेन इति तृतीया कथं भवति? कर्तृकरणयोः तृतीया। देवदत्ता गृहे सीदति। अत्र सप्तमी गृहे शब्दस्य कथं भवति? सप्तमी अधिकरणे। एवम् आदौ कारकसंज्ञायाः निर्णयः क्रियते। तदुत्तरं कस्मिन् अर्थे का विभक्ति प्रयुज्यते तस्याः निर्देशः क्रियते अष्टाध्याय्याम्। एवं केचित् वैयाकरणाः कारकचक्रम् अत्र अस्ति इति वदन्ति। एतत् चक्रं यथा रथचक्रं वर्तते, तस्य नाभिः वर्तते, अराः अपि सर्वासु दिक्षु गच्छन्तः तत्र दृश्यन्ते। अत्र मध्ये नाभौ, रथनाभौ क्रिया वर्तते, तस्य परिघः वर्तते। तत्र कर्ता करण संप्रदान कर्मन् अपादान अधिकरण एतानि कारकाणि भवन्ति। एतादृशं कारकचक्रं तत्र वर्तते। एतावत् पर्यन्तं प्राचीनभारते भाषा विषयकः विचारः कथं वैदिककालादेव आरब्धः, सः परिणतिं गच्छति पाणिनेर्व्याकरणे, पतञ्जलेर्महाभाष्ये, यास्काचार्यस्य निरुक्ते एतेषु ग्रन्थेषु एतेषां ग्रन्थानाम् अध्ययनम् अद्ययावत् प्रचलति। तत्र केवलं पाणिनेः अन्तिमसूत्रस्य निर्देशमहं कर्तुमिच्छामि। तत्सूत्रम् इति वर्तते। वृद्धिरादैच् इति अष्टाध्याय्याः आदिमं सूत्रम्। अन्तिमं सूत्रं रचयन् पाणिनिः ब्रूते
अस्य सूत्रस्य कश्चित् शास्त्रीयः अपि अर्थो वर्तते, तस्य चिन्तामहम् अधुना न करिष्यामि। किन्तु इति तस्य वचनस्य कथां कथयन्ती काचित् किंवदन्ती अत्र वर्तते। पाणिनिः वृक्षमूले सीदन् प्राङ्मुखः उपविश्य दर्भपवित्रपाणिः महता यत्नेन सूत्राणि प्रणयति स्म इति पतञ्जलिः पाणिनेर्वर्णनं करोति। स उपविश्य वृद्धिरादैश् इत्यारभ्य अष्टाध्याय अन्तं कर्तुम् अधुना प्रवृत्तः। तदानीमेव कश्चित् सिंहः तत्र आगतः। सिंहं दृष्ट्वा कश्चित् अन्यः पलायनं कुर्यात्, किन्तु अस्माकं ऋषिश्रेष्ठः पलायनं न करोत्। तत्रैव स असीदत्, किन्तु सिंहः तत्र आगत्य सिंहेन मुखम् उद्घाटितं तस्य पाणिनेः पुरतः खादितुं सा प्रवृत्ता। तदा पाणिनिः ब्रूते इति तस्य अन्तिमं वचनं अस्माभिः श्रुतं। तदनन्तरं वयं मुनिश्रेष्ठः सिंहेन खादितः इति इयं किंवदन्ति। किन्तु यद्यपि अस्तु इयं किंवदन्ति, यद्यपि पाणिनिः खादितः, तथापि अद्यापि वयं तं महामुनिं प्रतिदिनम्, अहं तु तं प्रतिदिनं स्मरामि। तं प्रणम्यैव मम दिनम् आरभ्यते। एवं वैयाकरणशिरोमणये पाणिनये नमो नमः इत्युक्त्वा अहमद्य विरमामि। सर्वेभ्यः श्रोतृभ्यः च धन्यवादान् वितरामि। अन्ते सैन् रेमोन् संस्कृतकेन्द्रस्य कार्यकर्त्री वसन्ती भगिनीं धन्यवादसमर्पणार्थम् आह्वयामि। नमो नमः। आशास्महे यत् अद्यतनभाषणस्य विषयः सर्वेभ्यः संस्कृतभाषाप्रेमिभ्यः अरोचत इति। सम्भाषणतः शास्त्रपर्यन्तम् इति संस्कृतभारत्याः ध्येयः अस्ति। अतः भाषिकचिन्तनं, व्याकरणम् इत्यादि विषयाणाम् अपि परिचयः अस्माभिः प्राप्तव्यः। प्राचार्यः श्रीमान् माधवदेशपाण्डे महोदयः समयं स्वीकृत्य बहु उत्तमरीत्या अस्मान् बोधितवान् इति महते सन्तोषाय। एतेन वयं सर्वे अपि प्रेरणां प्राप्य इतोपि पठनम् अनुवर्तयामः। महोदयाय हार्दं कार्तज्ञं निवेदयामि। सर्वेभ्यः दर्शकेभ्यः च धन्यवादान् समर्पयामि। एतस्मिन् कार्यक्रमे भागम् ऊढवद्भ्यः कार्यकर्तृभ्यः च धन्यवादान् समर्पयामि। अधुना शान्तिमन्त्रेण एतं कार्यक्रमं समापयामि। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः।